नानार्थे पादासनं नमः। नानार्थे पाद्यं नमः। नानार्थे हरिहेदकं स्वाहा। नानार्थे गन्धपुष्पाणि नानार्थे गन्धपुष्पाणि स्नानार्थे आसनं पादासनं पाद्यं हरिह्यं गन्धपुष्पं धूपं दीपं समर्पयामि। धूपपार्थे आसनार्थे ध्यानहं वंग जपाकुसुमसङ्कासं काश्यपेय महाजटी धन्त्वारे सर्वपापाघ्नं प्रणतस्मै दिवाकरं ध्यानपुष्पं समर्पयामि। आचमनं नैवेद्यं महामुद्रांग दश परिमगणानि दश मुद्रांग प्रदर्शये प्रार्थयित्वं ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशिभूमि सुत बुधश्च गुरुश्च शुक्र शनि राहु केतव सर्वे ग्रहा सन्ति करी भवन्तु। त्वमेव माताञ्च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवि देव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिह्वे दिवस्वामृतवे तदेव गोविन्द दामोदर माधवेति हरे मुरारे मधुकैटभारे गोविन्द गोपाल मुकुन्द सौरि जगेश नारायण कृष्ण विष्णु गोविन्द दामोदर माधवेति। नमो नारायणाय नमः। संकटे हो देव देवा श्री सत्यनारायण प्रीत्यर्थे बोलानंद कवार हरि बोल। श्री सत्यनारायण प्रीत्यर्थे बोलानंद कवार हरि बोल हरि बोल। नारायण नमः श्रुत्यं नरं चैव देवी सरस्वती व्यास ततो जयमुदीरयेत्। मुखं करोति वाचालं पङ्गुलं गयते गिरि यत्कृपां तमहं वन्दे परमानन्दमाधवः। ॐ नमो नारायणाय नमः। ନଡ଼ିଆ କୁରା ସରିଲାନି, ତୁ କାଠ ଟିକେ କୁଟେଇଥାନ୍ତୁ ପା, କାଠକୁ ଟିକେ ସରୁ କରିଥାନ୍ତୁ, ତୋର ତ ନଡ଼ିଆ କୁରା ସରିଲାନି। ସାର୍ ସାର୍ କାଠ ସରୁ ମୋଟା ମୋଟା ହଉଛି, ଧରିଥା ଦି ହାତର ଅଞ୍ଜଳା କରି। ଏକଦା ନାରଦ ଯୋଗୀ ପରାନୁଗ୍ରହ ବାଞ୍ଛୟା ପର୍ଯ୍ୟଟନ ବିବିଧାନ ଲୋକାନ ମର୍ତ୍ତ୍ୟ ଲୋକମୁପାଗତ ତତ୍ର ଦୃଷ୍ଟ୍वा जना सर्वे नाना क्लेश समन्विता नाना जोनि समुद्रपूर्णां क्लेशन्ते पाप कर्मभिः केनोपायन चेतसां दुःखनाशो भवेत् वृधं इति सचिन्त मनसा विष्णुलोकगतस्तदा सत्यनारायण पदे करुछि वन्दन पाला पद लेखिବା।